भक्त्या त्वनन्यया शक्यः अहमेवंविधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुम् च परन्तप भक्त्या तु अनन्यया शक्यः अहम् विधः अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तपनन्य भक्त्या त्वनन्यया शक्या अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप प्रवेष्टुं च परन्तप भक्त्या त्वनन्यया शक्या अहमेवं विधोर्जुन भक्त्या त्वनन्यया शक्याहमेवं विधोऽर्जुन द्रष्टुम् च तत्त्वेन प्रवेष्टुम् च परन्तपतुम् द्रष्टुम् च तत्त्वेन प्रवेष्टुम् च परन्तप भक्त्या त्वनन्यया शक्य अहमेवम् विधोऽर्जुना ज्ञातुम् द्रष्टुम् च तत्त्वेन प्रवेष्टुम् च परन्तप नन्यया शक्य अहमेवं विदोऽर्जुन ज्ञातुम् द्रष्टुम् च तत्त्वेन च